अधुना षष्ठस्य पाठस्य सुभाषितं पश्यामः। प्रथमं सुभाषितमस्ति कदर्थितस्यापि हि धैर्यवृत्तिः न शक्यते धैर्यगुणः प्रमाष्टुम् अधोमुखस्यापि कृतस्य वहने नाधः शिखा यान्ति कदाचित् एव। एक तुलना द्वारा उपमा द्वारा एक बिंदु तत्र कथितः अस्ति। ते कथयन्ति पश्यन्तु। यदि अग्निज्वाला अस्ति, वयं बलपूर्वकम् अपि यदि अधः कर्तुम् इच्छामः अग्निं, ज्वाला तदापि उपरि एव गमिष्यति, अधः न गच्छति। एवमेव ये धैर्यशालिनः जनाः भवन्ति, बुद्धिमन्तः भवन्ति, सदैव धैर्यं स्वीकुर्वन्ति, तेषां जीवने दुःखमेव यदि आगच्छति, तेषां सदैव हानि एव भवति, अनेक विपत्तयः तत्र भवन्ति, परन्तु ते धैर्य गुणं न त्यजन्ति। जैसे हम अग्नि की ज्वाला को कितना भी बलपूर्वक नीचे करें, अग्नि को नीचे लाएं, ज्वाला फिर भी ऊपर जाएगी। ठीक उसी प्रकार से धैर्यशाली लोग जो होते हैं, उन धैर्यशाली लोगों के जीवन में कितने भी कठिनाइयां आएं, वे अपने धैर्य गुण को नहीं छोड़ते हैं। यही भाव इस श्लोक में, इस सुभाषित में बताया गया है। एषः भावः एव अस्मिन् सुभाषिते उक्तः। अधुना अस्मिन् श्लोके संधियुक्तानि पदानि सन्ति। वयं पूर्वं पश्यामः। कदर्थितस्य अपि अधोमुखस्य अपि न अधः शिखः यान्ति कदाचित् एव। भवन्तः यदि स्वपुस्तकं पश्यन्ति, श्लोकं पश्यन्ति, तत्र लिखितमस्ति कदर्थितस्यापि। तो कदर्थितस्य अपि, अधोमुखस्यापि, अधोमुखस्य अपि, न अधः, न अधः, शिखा यान्ति, शिखः यान्ति, कदाचिदेव, कदाचित् एव। भवन्तः पश्यन्तु स्वपुस्तकं, तत्र संधियुक्तानि पदानि यानि सन्ति, तेषां संधिविच्छेदः दत्तः वर्तते। पुनः कोष्ठक मध्ये संधिनामपि तत्र लिखितं। कदर्थितस्य अपि सवर्णदीर्घसन्धिः, अधोमुखस्य अपि सवर्णदीर्घसन्धिः, न अधः सवर्णदीर्घसन्धिः, शिखः यान्ति विसर्गसन्धिः, तत्र विसर्गस्य लोपः अभवत्। अत्र वयं पश्यामः, तत्र शिखा तत्र वर्तते विसर्गः, परन्तु श्लोके विसर्गः न दृश्यते। एवमेव कदाचिदेव, कदाचित् एव। पुनः शब्दार्थः तत्र दत्तः वर्तते। पदविभागः अपि अस्ति। पूर्वं पदविभागं पश्यामः। कदर्थितस्य अपि हि धैर्यवृत्तिः न शक्यते धैर्यगुणः प्रमाष्टुम् अधोमुखस्य अपि कृतस्य वह्नेः न अधः शिखः यान्ति कदाचित् एव। पुनः अन्वयदृष्ट्या अर्थः अपि दत्तः वर्तते। वयं पश्यामः। कदर्थितस्य अपि, विभिन्न प्रकार की पीड़ा देने पर भी अनेक आपत्तयः आगच्छन्ति, तदापि धैर्यवृत्तिः, धैर्यशाली मनुष्यों का, अर्थात धैर्यशालिनः भवन्ति, तेषां धैर्यगुणः, धैर्य रूपी गुण, प्रमाष्टुम, मिटाना, मार्जनम इति न शक्यते, नहीं हो सकता, संभवम न अस्ति। अधोमुखस्य कृतस्य अपि, मुख नीचा करने पर भी, यदि वयं मुखम अधम अधः अपि कुर्मः, तदापि कस्य कस्य वा, वहने, अग्नि की, अग्नि का मुख नीचे कर देने पर भी
इति भावः। शिखः शिखाएं, लौ ज्वाला इति न कदाचिदेव कभी नहीं अधः यान्ति, अधः नीचे ही यान्ति गच्छन्ति, नीचे जाति। अधुना वयं भावं पश्यामः। वक्तुमिच्छति श्लोककारः कि यदि कोऽपि धैर्यशाली जनः अस्ति, यदि तस्य जीवने अनेकः विपत्तयः आगच्छन्ति, कदर्थितस्यापि, अथवा तस्मै यदि दुःखानि अपि दीयन्ते, विपत्तयः तत्र आगच्छन्ति, तदापि धैर्यवृत्ति, तस्य यः धैर्यवृत्तिः अस्ति, धैर्य गुणः अस्ति, धैर्ययुक्त स्वभावः यः अस्ति, तस्य स्वभावस्य धैर्य गुणः यः वर्तते, प्रमाष्टुं न शक्यते। कोऽपि मार्जनं कर्तुं तस्य समर्थः न भवति। सः धैर्य गुणः तस्मात् दूरे न गच्छति, तदापि सदैव धैर्ययुक्तः एव भवति। उदाहरणमस्ति, यथा अधोमुखस्य कृतस्य अपि वहने, कि अग्नेः मुखं कृतस्य करने पर भी, करणेनपि कुत्र अधः नीचे ही किं भवति, शिखा कदाचित् एव अधः न गच्छति, शिखा न गच्छति, शिखा ज्वाला तो सदैव उपरि एव गच्छति। यथा वहने अग्नेः ज्वाला कदापि अधः न भवति, न गच्छति, तथैव धैर्ययुक्त जनस्य, धैर्यशालिनः यः भवन्ति, तेषां जीवने दुःखानि आगच्छेयुः, तदापि तेषां धैर्यगुणः दूरे न गच्छति इति भावः। अधुना अस्य एव पाठस्य द्वितीयं सुभाषितं पठामः। सुभाषितमस्ति, नागुणी गुणिनं वेत्ति, गुणी गुणेषु मत्सरी, गुणी च गुणिरागी च, विरलः सरलो जनः। तत्र स्थानद्वये प्रमुखतः संधि वर्तते। प्रथममस्ति नागुणी न अगुणी, द्वितीयं स्थानं तत्र वर्तते सरलो जनः, सरलः जनः, अत्र ओ स्थाने विसर्गः अस्ति। अन्यथा तु सर्वाणि पदानि पृथक् पृथक् एव सन्ति, परन्तु तत्पश्चादपि वयं पदविभागं पश्यामः। न अगुणी गुणिनं वेत्ति, गुणी गुणेषु मत्सरी, गुणी च गुणरागी च, विरलः सरलः जनः। अस्य सुभाषितस्य अन्वयः भविष्यति, अगुणी गुणिनं न वेत्ति, गुणी गुणेषु मत्सरी, गुणी च गुणरागी च, सरलः जनः विरलः। पुनः अत्र एक भवति इति पदस्य आवश्यकता भविष्यति, अतः वयं कोष्ठके लिखितवन्तः। यद्यपि श्लोके न अस्ति, परन्तु आवश्यकता अर्थदृष्ट्या भविष्यति। अत्र कः भावः? मूलतः कथयितुम् इच्छति, अस्मिन् संसारे यः गुणवान् अपि भवेत्, अन्येषां गुणानां प्रशंसामपि यः करोति, तादृशः जनः प्रायः न प्राप्यन्ते। किमर्थम्? उत्तरं यच्छति, अगुणी गुणिनं न वेत्ति। अगुणी, यः जनः अगुणी अस्ति, अर्थात् यस्मिन् जने कोऽपि गुणः न अस्ति, यः गुणवान् न अस्ति, तादृशः जनः गुणिनं, अन्ये जनाः गुणिनः जनाः सन्ति, गुणवन्तः ये जनाः सन्ति, तेषां गुणं न अवगच्छन्ति, न जानन्ति। अर्थात् गुणयुक्तः यः जनः अस्ति, तम् अवगन्तुम् एषः अवगुणी जनः, अगुणी जनः समर्थः न भवति। जो ऐसा व्यक्ति है जिसमें कोई गुण नहीं है,
वो गुणवान व्यक्ति को समझ ही नहीं पाता है। सह ए भावा कि यह अगुणी अस्ति सह गुणयुक्तम जनम न जानाति अर्थात न अवगच्छति, उसे वो समझ ही नहीं पाता है, उसकी दृष्टि में उसका कोई मूल्य नहीं है। परंतु कोपि गुणी व्यक्ति भवेत्, परंतु एक समस्या आगच्छति। गुणी व्यक्ति सर्वदा ईर्ष्यायुक्तः अपि भवति, प्रायः सर्वदा न कथयामः, प्रायः ईर्ष्यायुक्ता भवन्ति। प्रायः गुणी लोग ईर्ष्यायुक्त हो जाते हैं। किन से? ये अन्य गुणवन्तः जनाः सन्ति, जो दूसरे गुण वाले लोग होते हैं उनसे ईर्ष्या करते हैं। एषः भावः तत्र आगच्छति, गुणी गुणेषु मत्सरी। कोऽपि गुणी व्यक्ति अस्ति सः अन्य गुणवत्सु मत्सरी अर्थात ईर्ष्यां करोति। अतएव ते वदन्ति कोऽपि गुणी अपि भवेत्, गुणयुक्तः अपि भवेत्, गुणरागी अपि, अर्थात ईर्ष्यां न कुर्यात्। गुणी अपि अस्ति स्वयं, पुनः ईर्ष्यामपि न करोति, तादृशः जनः। सो गुणी च गुणरागी च, स्वयं गुण वाला और गुण के प्रति उसका अनुराग, ईर्ष्या न करने वाला। गुणी च गुणरागी च एतादृशः सरलः जनः, इस प्रकार का सरल व्यक्ति, एतादृशः सरलः जनः, यह स्वयं गुणी अपि अस्ति, पुनः अन्यैः जनैः सह गुणकारणात् ईर्ष्यामपि न करोति, तादृशः जनः विरलः, अर्थात प्रायः न प्राप्यते, काठिन्येन प्राप्यते, सर्वत्र न प्राप्यते, यदा कदा एव प्राप्यते, सर्वदा न। तो तादृशः जनः सरलः जनः सः सरलः भवति। यह गुणी अपि अस्ति, गुणरागी अपि अस्ति, ईर्ष्यामपि न करोति। तादृशः सरलः जनः सर्वदा सर्वत्र न प्राप्यते। ऐसे लोग जो गुणवान भी होते हैं और गुणी लोगों का सम्मान भी करते हैं, उनके प्रति उनका सम्मान रहता है, आदर रहता है, ऐसे लोग सरल लोग कहलाते हैं। और वे सब स्थानों पर और सब हमेशा सर्वदा प्राप्त नहीं होते। तादृशः जनः विरलः भवन्ति, यदा कदा एव तादृशः जनः प्राप्यते। यह गुणी अपि भवेत्, यह गुणरागी अपि भवेत् इति।